श्री गुरुभ्यो नमः। स्वागतं सर्वेभ्यः। साहित्यदर्पणस्य पाठः अनुवर्तते। तत्र सात्विक नायक गुणेषु शोभा इत्ययम् अन्यतमः। तस्य उदाहरणमपि अस्माभिः पूर्वस्मिन् पाठे दृष्टम्। अहमेव मतो महीपतेरिति सर्वः प्रकृतिषु अनु अचिन्तयत् उदधेरिव निम्नगाशतेषु अभवन्नास्य विमानना क्वचित् इति। एवम् अन्यदपि इति उक्त्वा विश्वनाथः अन्येषाम् उदाहरणानि वस्तुतः न दर्शितवान्। तत्र अधिके स्पर्धा इत्यस्य उदाहरणं भवति, न खलु निर्जित्य रघुं प्रति भवान् इत्यादिषु वाक्येषु। पुनः नीचे घृणा इत्यस्य उदाहरणं भवति, राज्यस्य कृते कृतदासस्तपस्वी मतङ्गहतकः इत्येतत्। शूरतायाः उदाहरणं भवति, अन्तकस्यान्तकोऽहम्। उत्तंसयिष्यति कचांस्तव देवि भीमः इत्यादौ महोत्साहः दृश्यते, तस्य उदाहरणं भवति। तथैव पणबन्धमुखात् गुणानजः शरुपायुक्त निरीक्ष्य तत्फलम् इत्यत्र दक्षतायाः उदाहरणमस्ति। एवमेव सर्वेषामपि उदाहरणानि अस्माभिः काव्येषु द्रष्टव्यानि। इदानीं द्वितीयः गुणः भवति विलासः। तस्य लक्षणमेवम् उक्तं विश्वनाथेन, धीरा दृष्टिर्गतिश्चित्रा विलासे सस्मितं वचः इति। तत्र दृष्टिः विलासे, दृष्टिः धीरा, चित्रागतिः वचः सस्मितं। दृष्टिः धीरा, चित्रागतिः वचः सस्मितम् इति अन्वयः। दृष्टिः नाम विलोकनम्। धीरा भवति नाम अचञ्चला भवति, चाञ्चल्यं न भवति द्रष्टौ। चित्रा नाम आश्चर्य, आश्चर्यकरी। गतिः गमन, पदन्यासः। वचः वाक् सस्मितं भवति, स्मितयुक्तं, मन्दहासयुक्तं भवति। तस्य उदाहरणमेवं दत्तं विश्वनाथेन, दृष्टिस्त्रणीकृतजगत्त्रयसत्त्वसारा, धीरोद्धता नमयतीव गतिर्धरित्रीं, कौमारकेऽपि गिरिवद् गुरुतां दधानः, वीरो रसः किमयमेत्युत दर्प एव। उत्तररामचरितस्य एतत् पद्यं वर्तते। कुशदर्शनानन्तरं रामस्य उक्तिः इयम्। दृष्टिः, तस्य विलोकनं कथमासीत्? त्रणीकृतजगत्त्रयसत्त्वसारा। त्रणीकृतः नाम तृणवत् तुच्छत्वेन गणितः। जगत्त्रयस्य नाम त्रिभुवनस्य, सत्त्वानां नाम प्राणिनां सारः, बलम्। यया सा दृष्टिः त्रणीकृतसत्त्वसारा, दृष्टिः इत्यस्य विशेषणं तत्। धीरोद्धता नाम धीरा नाम अव्याकुला, व्याकुलता रहिता। उद्धता सदर्पा गतिः, पादक्षेपः। धरित्रीं नाम पृथ्वीं, नमयति नतां करोति। इव कौमारके नाम शैशवे अपि गिरिवत् गुरुतां दधानः, गिरिवत् पर्वतवत्। गुरुतां दधानः नाम भारवत्वं वहन्। अयं वीरः उत्साहस्थायीभाववान् वीरः। रसः नाम मूर्तिमान् रस एव, मूर्तिमान् वीर एव, वीरो रसः।
उत उत नाम अथवा दर्प एव मूर्तिमान इति अन्वय वीरो रस अथवा दर्प मूर्ति नाम देहं प्राप्य आगतः इव वर्तते एषः कुशः इत्यर्थः रामस्य वचनमेतत् अत्र धीरदृष्टि विचित्रगति इत्यादीनां विलासः कुशस्य प्रतिपादितः वर्तते अग्रिमगुणः भवति माधुरी संक्षोभेष्वपि अनुद्वेगः माधुर्यं परिकीर्तितम् संक्षोभेष्वपि अनुद्वेगः माधुर्यमिति कीर्तितम् उक्तमस्ति संक्षोभेषु नाम उद्वेगकारणेषु सत्स्वपि उद्वेगस्य कारणानि तु बहूनि भवन्ति तथापि यः अनुद्वेगः यस्य चाञ्चल्यं नास्ति तद् माधुर्यमिति परिकीर्तितम् अन्यत् इत्युक्ते उदाहरणं देयमासीत् परन्तु उदाहरणं तु ऊह्यम् इति उक्तमस्ति श्रुताप्सरो गीतिरपि क्षणेऽस्मिन् हरः प्रसङ्ख्यानपरो बभूव इत्यादिषु एतद् उदाहरणं दातुं शक्यते अग्रिमगुणः गाम्भीर्यम् भीशोकक्रोधहर्षाद्यैः गाम्भीर्यं निर्विकारता भीशोकक्रोधहर्षाद्यैः निर्विकारता गाम्भीर्यमिति उच्यते भीशोकक्रोधहर्षाद्यैः तत्र भीः नाम भयं भीतिर्भीसाध्वसंभयम् इति उक्तमस्ति कोशे शोकः नाम शुक् क्रोधः नाम कोपः हर्षः नाम सन्तोषः प्रमोदः इत्यादिभिः निर्विकारता विकारभावः नास्ति यदि तद् गाम्भीर्यम् इति उच्यते एतादृशविषयेषु सामान्यतः यदा भयं भवति शोकः भवति क्रोधः हर्षः इत्यादि भवति चेत् विकारभावः भवत्येव सामान्यमानवानां किन्तु श्रीरामचन्द्रादयः तथा आसन् एतादृशसन्दर्भेषु अपि ते अत्यन्तं निर्विकाराः भवन्ति स्म विकारं न दर्शयन्ति मुखे गाम्भीर्यम् इति उच्यते सः गुणः तस्य एकम् उदाहरणं भवति आहूतस्याभिषेकाय विसृष्टस्य वनाय वा न मया लक्षितस्तस्य स्वल्पोऽप्याकारविभ्रमः अभिषेकाय आहूतः दशरथः निर्णयं कृतवान् आसीत् रामस्य युवराज्याभिषेकं करोमि इति तदुक्तम् अपि रामस्य कृते उक्तं भवतः कृते युवराज्याभिषेकः भवति इति तदा यौवराज्याभिषेकाय आहूतस्य आकारितस्य किन्तु तदनन्तरं किं जातं कैकेय्याः वचनं श्रुत्वा दशरथः वनं गन्तुं रामं प्रति आदिदेश तदा वनाय विसृष्टस्य तस्य स्वल्पोऽपि आकारविभ्रमः न लक्षितः मया स्वल्पोऽपि इदानीम् अभिषेकाय आहूतः इत्युक्ते मनसि सन्तोषः जायते तेन सह मन्दहासेन वा अन्यरीत्या वा सन्तोषं प्रकटयेत् परन्तु न प्रकटितवान् श्रीरामः तथैव विसृष्टस्य वनाय वा भवता वल्कलं धृत्वा वनं प्रति गन्तव्यम् इति यदा उक्तं तदा मनसि दुःखं जातम् इति तेन न दर्शितं दुःखं जातं न स्यात् प्रायः परन्तु सन्दर्भस्तु दुःखस्य आसीत् तथापि स्वल्पोऽपि आकारविभ्रमः मया न लक्षितः रामस्य मुखे आहूतस्य अभिषेकाय अभिषेकार्थम् आहूतस्य रामस्य मुखे सन्तोषः अपि न दृष्टः वनाय विसृष्टस्य रामस्य मुखे दुःखमपि न दृष्टम् स्वल्पोऽपि आकारविभ्रमः नासीत् एष गुणः
गांभीर्यमिति उच्यते, निर्विकारता। अग्रे धैर्यम्, व्यवसायात् अचलनम् धैर्यम् विघ्ने महत्यपि, महति विघ्ने अपि, व्यवसायात् अचलनम् धैर्यम् इति उच्यते। महति विघ्ने, महति विघ्ने नाम अंतराये, महान विघ्नः अस्ति चेदपि व्यवसायात् स्वनियोगतः अचलनम् नाम अस्खलनम् धैर्यम् इति उच्यते। प्रारब्धम् उत्तमजना न परित्यजन्ति इत्यादि वाक्यवत्, आरब्धम् यद्वर्तते तत् महति विघ्ने उत्पादिते सत्यपि, आगते सत्यपि न त्यज्यते कार्यम्, एतत् धैर्यमिति उच्यते। यथा उदाहरणं दर्शयति, श्रुताप्सरो गीतिरपि क्षणेऽस्मिन् हरः प्रसंख्यानपरो बभूव, आत्मेश्वराणां नहि जातु विघ्नाः समाधिभेदप्रभवो भवन्ति। श्रुताप्सरो गीतिरपि क्षणेऽस्मिन्, अस्मिन् क्षणे, अस्मिन् अवसरे नाम वसन्तकाले इत्यर्थः। श्रुताप्सरो गीतिभिः, गीतिः आकर्णित अप्सरो गानः अपि हरः नाम शङ्करः शिवः प्रसंख्यानपरः नाम समाधितत्पर एव बभूव, विघ्नाः अन्तरायाः जातु कदाचिदपि आत्मेश्वराणां, ये आत्मनि ईश्वराः भवन्ति, आत्मनि प्रभवः भवन्ति इत्युक्ते जितेन्द्रियाः इत्यर्थः। स्वस्य उपरि अन्येषां प्रभुत्वं न भवति, स्वकीयस्यैव प्रभुत्वं भवति, ते आत्मेश्वराः जितेन्द्रियाः। समाधिभेदप्रभवः समाधिभङ्गसमर्थाः न भवन्ति, न भवन्त्येव नाम येन केनापि कारणेन तेषां समाधिभङ्गः न जायते। अग्रे तेजः, अधिक्षे पापमानादेः प्रयुक्तस्य परेण यत् प्राणात्यये प्यसहनं तत्तेजः समुदाहृतम्। परेण प्रयुक्तस्य अधिक्षेप अपमानादेः प्राणात्यये अपि यत् असहनं तत् तेजः समुदाहृतम् इति अस्ति। परेण नाम अन्येन, शत्रुणा, अपकारिणा। प्रयुक्तस्य नाम कृतस्य, अधिक्षेप अपमानादेः, अधिक्षेपः नाम निन्दावाक्यानि, निन्दावचनस्य अपमाननस्य च, अपमाननस्य अन्यैः कृतम् अपमाननं यद्भवति तेनापि तस्यापि प्राणात्यये प्राणसङ्कटेऽपि असहनम् अमर्षणं, प्राणसङ्कटसन्दर्भेऽपि सहनसहते वैरिकृतम् अपमाननं तत् तेजः समुदाहृतम्। तत्र वाग्वेषयोः मधुरता तद्वत् शृङ्गारचेष्टितं ललितम्, ललितस्य लक्षणं वदति। वाग्वेषयोः मधुरता, वाचि वेषे च माधुर्यं, तद्वत् शृङ्गारचेष्टितं यद्भवति तद् ललितमिति उच्यते। दानं सप्रियभाषणमौदार्यं शत्रुमित्रयोः समता, सप्रियभाषणं दानं शत्रुमित्रयोः समता औदार्यम्, एवं गुणानां ललित औदार्य इति इत्येतेषामपि लक्षणम् एवम् उक्तवान् विश्वनाथः। एवं वाग्वेषयोः मधुरता, रमणीयता,
श्रृङ्गारचेष्टितं नाम कामुकव्यवहारः ललितमित्युच्यते। सप्रियभाषणं नाम प्रियवचनसहितं दानं वितरणं। शत्रुमित्रयोः नाम रिपौ पुनः सुहृदि च समता तुल्यभावः। तुल्यो मित्रारिपक्षयोः इति भगवद्गीतायां यदुक्तमस्ति तद्वत् औदार्यमिति उच्यते। एषाम् उदाहरणानि ऊह्यानि उदाहरणानि विश्वनाथेन न दत्तानि। तत्र तेजसः एवमुदाहरणं वक्तुं शक्यते। पुरोजन्मा नाद्यप्रभृति मम रामः पुनरहम्, न पुत्रः पौत्रो वा रघुकुलभुवां न क्षितिभुजाम्। अधीरं धीरं वा कलयतु जनो मामयमहो, मया बद्धो दुष्टद्विजदमनदीक्षापरिकर। अत्र परशुरामेण आक्षिप्तस्य लक्ष्मणस्य उक्तिः इयम्। एवमेव ललितस्य उदाहरणं भवति प्रसादे वर्तस्व प्रकटयमुदं संत्यज ऋषं, प्रिये शिष्यत्यङ्गान्यमृतमिव ते सिञ्चतु वचः, निधानं सौख्यानां क्षणमभिमुखं स्थापय मुखं, न मुग्धे प्रत्येतुं प्रभवति गतः कालहरिणः। तथैव विलासिनी विभ्रमदन्तपत्रमापाण्डुरं केतकबर्हमन्यः, प्रिया नितम्बोचितसन्निवेशैः विपाटयामास युवानखाग्रैः इत्येतदपि तस्य ललितस्य उदाहरणं भवति। अत्र वाङ्मयं मधुरता। एते वयममीदारा कन्येयं कुलभूषणा, ब्रूतकेनार्थिनो यूयम् अनास्था बाह्यवस्तुषु। अत्र सप्तर्षीन् प्रति हिमालयस्य उक्तौ दानं वर्तते। इतः परम् एतावत्पर्यन्तमपि नायकस्य विचारः प्रतिपादितः। इतः परं नायिका विचारः प्रतिपाद्यते। अथ नायिका त्रिविधा, स्वान्या साधारणा स्त्रीति, नायकसामान्यगुणैर्भवति यथासम्भवैः युक्ता। इदानीम् आलम्बनो नायकादिः इति यदुक्तं पूर्वं, तत्र आदिपदेन नायिका अपि गृहीता। अथ नाम नायक, तत्सहायनिरूपणानन्तरम् यथा संभवैः नाम नारी जनोचितैः। अनेन दक्षता उत्साह तेजांसी नायिकानां न वर्णनीयानि, तेषां तु पुरुषस्यैव सात्विकगुणे परिगणनात् इत्येतत् ज्ञायते अनेन वाक्येन। नायकसामान्यगुणैः नाम नेता यः भवति नायकः, नायके ये गुणाः भवन्ति सामान्यगुणाः त्यागिता इत्यादि, तादृशगुणैः एताः अपि युक्ताः भवन्ति। सा च नायिका, स्वा अन्या साधारणा स्त्री। स्वा नाम स्वकीया नायिका भवति, अन्या नाम परकीया भवति, साधारणा इत्युक्ते सामान्या इति, इत्थं त्रिविधा भवति नायिका। वृत्तौ एवं विवृणोति, नायिका पुनर्नायकसामान्यगुणैः त्यागादिभिः यथासम्भवैः युक्ता भवति। सा च स्वस्त्री अन्यस्त्री साधारणस्त्री इति त्रिविधा। नायकसामान्यगुणैः नेतृसाधारणगुणैः, नेता नायकः, तेन साधारणाः गुणाः ये सन्ति तैः, यथासम्भवैः सम्भवानुसारिभिः त्यागादिभिः युक्ता भवति नायिका। सा नायिका स्वस्त्री नाम निजपत्नी इति उच्यते। अन्यस्त्री नाम परकीयस्य पत्नी। साधारणस्त्री इत्युक्ते सामान्या महिला इति त्रिविधा त्रिभेदयुक्ता भवति। तत्र स्वस्त्री कीदृशी भवति इति तस्याः उदाहरण लक्षणं वदति। विनयार्जमादियुक्ता गृहकर्मपरा पतिव्रता स्वीया। विनयार्जवादियुक्ता गृहकर्मपरा पतिव्रता स्वीया भवति, स्वीया नायिका इति। विनयार्जवादियुक्ता, विनयः नाम नम्रता,
आर्जवम नाम सारल्यम सरलता तेन आदि शब्दः प्रयुक्तो वर्तते तेन सदाचारादीनां ग्रहणं भवति एतैः युक्ता पुनः ग्रहकर्मपरा ग्रहिणी ग्रहस्थोपयोगी कार्येषु नैपुण्यं यस्याः वर्तते सा पतिव्रता नाम साध्वी एतादृशी स्त्री स्वीया नायिका इति उच्यते सामान्यतस्तु स्वस्य स्त्री स्वीया भवति स्वस्य पत्नी किंतु काव्ये सर्वोपि पत्नीजनः नायिकात्वं भजते वस्तुतः परं तथा नास्ति नायिकात्वं न भजन्ते भजते अपितु विनीता सरलस्वभावा ग्रहकर्मव्यापृता साध्वी स्त्री एव नायिका इति अत्र ज्ञेयमस्ति सर्वाः अपि स्त्रियः नायिकाः भवितुं न अर्हन्ति इत्येतद् अत्र सूचितमस्ति पुनः अविनीता कुटिला उदासीना व्यभिचारिणी इत्येताः तु स्वीया अपि नैव नायिकात्वेन काव्ये व्यवहार्याः अपि न सन्ति नाम केवलं स्वीयनायिकात्वेन इत्येव न परन्तु काव्ये न व्यवहार्याः एव तेन स्वस्त्रीविशेषण विशेषाणामेव स्वीयात्व अवधारणात् एवं स्वीया नायिका वर्तते यथा रामस्य सीता भवति पुनः नलस्य दमयन्ती इत्यादि तस्य उदाहरणमेकं दर्शयति लज्जा पर्याप्त प्रसाधनानि परभर्त्र निष्पिपासानि अविनय दुर्मेधानि धन्यानां गृहे कलत्राणि एतत्तु संस्कृत छाया भवति प्राकृतपद्यमस्ति लज्जा नाम व्रीडा एव पर्याप्तं प्रसाधनं पर्याप्तं अलङ्कारः आभरणादिभिः भूषिता नैव स्यात् तथापि लज्जा एव अलङ्कारः यस्याः परभर्तृ निष्पिपासानि परभर्तृषु नाम परपुरुषेषु निष्पिपासानि अभिलाषरहितानि अविनय दुर्मेधानि अविनये नाम अशिष्टतायां दुर्मेधानि दुर्मेधाः नाम अनभिज्ञाः भवन्ति दुष्कार्येषु प्रवृत्तिरेव न भवति यतोहि अनभिज्ञाः तादृशकार्याणि करणीयानि अथवा अकरणीयानि इति विचारः एव तत्र न सङ्गच्छते न जानन्त्येव जानन्ति चेदेव करणीयानि वा अकरणीयानि वा इति विचारः भवति परन्तु एताः न जानन्त्येव इति अत्र तात्पर्यं भवति एतादृशकलत्राणि धन्यानाम् एव गृहे भवन्ति इति तात्पर्यं वर्तते सापि कथिता त्रिभेदा मुग्धा मध्या प्रगल्भेति सा स्वीया नायिका अपि त्रिधा कथिता मुग्धा मध्या प्रगल्भा इति त्रिभेदा तत्र मुग्धायाः लक्षणं भवति प्रथमावतीर्ण यौवनम यौवन मदन विकार प्रथमावतीर्ण यौवन मदन विकार रतौ वामा कथिता मृदुश्च माने समधिक लज्जावती मुग्धा इति प्रथमावतीर्ण यौवन मदन विकार रतौ वामा माने मृदुः च समधिक लज्जावती मुग्धा कथिता इति अन्वयः प्रथमावतीर्ण यौवन मदन विकार प्रथमावतीर्णौ नाम अभिनव उन्मेषौ यौवन मदन विकारौ नाम तारुण्य अनंग विभ्रमौ यस्याः सा एतादृशी भवति प्रथमावतीर्ण यौवन मदन विकारा रतौ वामा सुरते सा प्रतिकूला वामा इत्यस्य प्रतिकूला इत्यर्थः माने नाम प्रणयकोपे मृदु कोमल चित्ता समधिक लज्जावती प्रचुर व्रीडोपेता अत्यन्तं लज्जावती इत्यर्थः मुग्धा इति कथिता प्रथमावतीर्ण यौवन मदन विकार रतौ वामा माने मृदु समधिक लज्जावती चेति मुग्धायाः लक्षणानि उक्तानि एषु एकमपि लक्षणं मुग्धात्वस्य साधकम् एतानि सर्वाणि अपि लक्षणानि तत्र भवितव्यानि इति न एकं लक्षणम् अन्वेति चेदपि तत्र
सा मुग्धा नायिका भवितुम् अर्हति। प्रथमावतीर्ण यौवना इत्यस्य उदाहरणमेवं दर्शयति। मम तातपादानाम् इत्युक्त्वा तेषामेव एकं पद्यं वर्तते। मध्यस्य प्रतिमानमेति जघनम् वक्षोजयोर्मन्दता दूरं यात्युदरं च रोमलतिका नेत्रार्जवं धावति। कन्दर्पं परिवीक्ष्य नूतनमनो राज्याभिषिक्तं क्षणात् अङ्गानीव परस्परं विदधते निर्लुण्ठनं सुभ्रुवः। सुभ्रुवः नाम सुन्दर्याः। जघनं कटिपुरोभागः। मध्यस्य नाम कटिदेशस्य प्रतिमानं शैशवकालीन स्थूलतां एति प्राप्नोति। शैशवे हि या मध्यभागस्य प्रथुता सा जगनभागेन प्राप्ता इति तात्पर्यं वर्तते। तस्याः वक्षोजयोः कुचयोः मन्दतां नाम अल्पतां दूरं याति। अत्यन्तं उरः याति दूरं याति नाम शैशवे या कुचयोः स्वल्पता सा उदरेण प्राप्ता उदरं प्रति याति। नाम उदरः स्वल्पं किन्तु कुचौ पीनं सञ्जातौ इति ज्ञेयम्। रोमलतिका नाम रोमराजिः नेत्रार्जवं नयनसरलतां धावति नाम गच्छति। नेत्रे च रोमराजेः कौटिल्यं प्राप्नुतः इति। सुभ्रुवः नाम सुन्दर्याः अङ्गानि अवयवाः। जघनादयः कन्दर्पं कामं नूतनमनोराज्याभिषिक्तं प्रत्यग्रमानसराज्यगृहीताभिषेकं मनसि मनोराज्यं सः मनोराज्ये सः अभिषिक्तः इत्युक्ते तत्र अभिषिक्तः इत्युक्ते स्थापितः सः तत्र स्थानं प्राप्तवान् इत्यर्थः। परिवीक्ष्य दृष्ट्वा परस्परं नाम अन्योन्यं निर्लुण्ठनं नाम मोषणव्यापारं चौर्यं विदधते कुर्वन्ति इव वर्तते इति अस्य प्रथमावतीर्णयौवना इत्यस्य एतदुदाहरणं भवति। तत्र प्रथमावतीर्णमदनविकारा इत्यस्यापि एकम् उदाहरणं दर्शितम्। एतत्तु प्रभावती परिणयः इति विश्वनाथेनैव यद् लिखितमस्ति तस्मात् काव्यात् उद्धृतम्। दत्ते सालसमन्थरं भुविपदं निर्याति नान्तःपुरात् नोद्दामं हसति क्षणात् कलयते ह्रीयन्त्रणां कामपि किञ्चित् भावगभीरवक्रिमलवस्पृष्टं मनाग् भाषते स्वभ्रूभङ्गमुदीक्ष्यते उदीक्षते प्रियकथामुल्लापयन्तीं सखी। सा नाम प्रभावती। प्रभावती परिणयः इत्यस्मात् काव्यात् स्वीकृतमिदं पद्यं। तत्र प्रभावत्याः एव वर्णनमस्ति। सा प्रभावती भुवि नाम पृथिव्यां। पदं चरणं सालसमन्थरं। सालसं नाम आलस्ययुक्तम्। अत एव मन्थरं नाम मन्दं। दत्ते स्थापयति अन्तःपुरात् अवरोधात् न निर्याति बहिः एव नागच्छति। उद्दामं नाम उद्धतं न हसति। क्षणात् नाम अल्पकालादेव कामपि अनिर्वचनीयां ह्रीयन्त्रणां नाम लज्जाजनितपीडां कलयते अनुभवति नाम किञ्चित् भाव गभीर वक्रिम लवस्पृष्टं किञ्चित् भावेन नाम केनापि अनिर्वचनीयेन अभिप्रायेण गभीरेण नाम परेषां दुर्बोधेन केवलं स्वयमेव ज्ञातुं शक्नोति अन्ये ज्ञातुं न शक्नुवन्ति। वक्रिम लवेन कुटिलता लवेन लवः नाम स्वल्पमित्यर्थः स्पृष्टं युक्तम् मनाक् नाम अल्पं भाषते जल्पति बहु न भाषते। प्रियकथां प्रियस्य कथां दयितस्य चर्चा उल्लापयन्ति कथयन्ति सखी वयस्यां। सभ्रूभङ्गं
भ्रूभंग व्यापार सहितं यथा स्यात् तथा उद्वीक्षते मुखम उन्नमय पश्यति। अत्र ह्रीयंत्रणाम् इत्यनेन अंकुरितस्यापि कामस्य तत्कालीन प्रबल लज्जया तिरोधान सूचनात् प्रिय कथोपकथनात् सभ्रूभंग वीक्षणेन च कामाभिलाष सूचनेन च अस्याः प्रथमावतीर्ण मदन विकारा इति ज्ञेयम्। तत्र रतौ वामा इति अस्ति, तस्याः एकम् उदाहरणम् एवं दर्शयति। द्रष्टा दृष्टिमधो ददाति कुरुते नालापमाभाषिता, शय्यायां परिवृत्य तिष्ठति बलाद् आलिंगिता वेपते, निर्यान्तीषु सखीषु वासभवनान् निर्गन्तुमेवेहते, जाता वामतयैव संप्रति मम प्रीत्यै नमोढा प्रिया। द्रष्टा नाम अवलोकिता सती, दृष्टि स्वस्य विलोकनम्, अधः नाम अधोभागे ददाति अर्पयति, आभाषिता नाम आलपिता सती आलापं सल्लापं, न कुरुते न विदधाति, शय्यायां शयने परिवृत्य नाम तद्दिशि पृष्ठं कृत्वा तिष्ठति स्थिता भवति, बलात् नाम हठात् आलिंगिता आश्लिष्टा सती वेपते कंपते, सखीषु वयस्यासु वासभवनात् नाम गर्भागारात् निर्गन्तुं निर्यातुम् एव ईहते चेष्टते, इत्थञ्च वामतया नाम रतौ प्रतिकूलतया एव नमोढा नमपरिणीता प्रिया दयिता मम प्रीत्यै जाता प्रमोदाय जाता, ताम दृष्ट्वापि अहम् प्रमोदमेव अनुभूतवान् संतोषमेव अनुभूतवान्। कुतः संतोषः भवति रतौ वामा चेदपि इत्युक्ते तत्र अतीव कौतुकजननात् इति व्यंग्यः भवति, तस्याः एतादृश चेष्टया कौतुकं जातं तस्य मनसि, तेन सह संतोषम् अनुभूतवान्। अत्र दृष्टेः अधोदर्शनेन नाम दृष्टिः अधकृता इति यदुक्तं, मौनावलम्बनेन वैमुख्योपवेशनेन कंपनेन बहिर्गमनप्रयासेन रतौ अस्याः वामात्वं दर्शितम्। तथैव माने मृदु इत्यस्य उदाहरणम्। सा पत्युः प्रथमापराधसमये सख्योपदेशं विना नो जानाति सविभ्रमांगवलना वक्रोक्ति संसूचनं, स्वच्छैरच्छ कपोलमूलगलितैः पर्यस्त नेत्रोत्पला, बाला केवलमेव रोदिति लुठन् लोलालकैरश्रुभिः। सा बाला पत्युः दयितस्य प्रथमापराधसमये अपरस्त्रीसंसर्गरूप अपराधः कृतः तेन, तस्य प्रथमज्ञान यदा अभूत् तस्मिन् समये सख्योपदेशं विना सख्येन नाम सुहृद्भावेन यः उपदेशः नाम मानकरणशिक्षा, कथं कोपः प्रकटयितव्यः कथं मानं रक्षितव्यम् इत्यादि, तादृशशिक्षा तस्याः नासीत्। अतः तादृशशिक्षां विना सविभ्रमाङ्गवलना, सविभ्रमा नाम सविलासा, या अङ्गवलना अवयव परावर्तन इतस्ततः लुठन असम्मुखत्वम्, पत्यौ नाम धर्तुम् उद्यते अपसारणानि, वक्रोक्ति संसूचनम् नाम वक्रोक्तेः नाम कुटिल उक्तेः नाम तस्य अपराधव्यञ्जक वचनानां संसूचनम् नाम प्रकाशनम् उक्तिः, किमपि सा न जानाति नावगच्छति, परन्तु किं कृतवती तर्हि स्वच्छैः नाम अत्यन्तं निर्मलैः अच्छकपोलमूलपतितैः, अच्छयोः नाम स्वच्छयोः तेन सुन्दरयोः कपोलयोः गण्डफलकयोः मूलात् पतितैः लुठन् लोलालकैः, लुठन्तः
लोलाः नाम चञ्चलाः अलकाः येषु तैः अश्रुभिः बाष्पैः पर्यस्त नेत्रोत्पला पर्यस्ते नाम आकुले नेत्रोत्पले नयनकमले यस्याः सा तादृशी केवलं रोदिति अन्यत् किमपि एतादृशमानयुक्तवचनानि वक्तुं सा न जानाति अत्र सापराधमपि पतिं प्रति रूक्षव्यवहारमपहाय केवल रोदनात् अस्याः मानेपि मृदुत्वम् इति ज्ञायते स्पष्टं वर्तते तथैव समधिकलज्जावती इत्यस्य उदाहरणं तत्र तु पूर्वं उक्तमेव दत्ते सालसमन्थरम् इत्यादि श्लोकः पूर्वम् उक्तः तत्र समधिकलज्जावती इत्येतत् प्रथमावतीर्णमदनविकार एव अतः तदेव उदाहरणमत्रापि अन्वेति इदानीं मध्या मध्या नायिका कीदृशी भवति मध्या विचित्रसुरता प्ररूढस्मरयौवना ईषत् प्रगल्भवचना मध्यमव्रीडिता मता विचित्रसुरता प्ररूढस्मरयौवना ईषत् प्रगल्भवचना मध्यमव्रीडिता मध्या इति मता विचित्रसुरता नाम अद्भुतसुरता प्ररूढस्मरयौवना स्मरः नाम कामः यौवनं तारुण्यं ते स्मरयौवने स्मरः कामः च तारुण्यं च प्ररूढे मुग्धापेक्षया अतिरेकेण उत्पन्ने स्मरयौवने नाम यस्याः सा स्मरयौवने यस्याम् उत्पन्ने सा ईषत् प्रगल्भवचना नाम ईषदेव प्रगल्भं नाम द्रष्टता तादृशं वचनं अल्पद्रष्टं वचनं सा मध्यमव्रीडिता व्रीडा स्वल्पापि न अत्यन्तमपि न अस्याः सञ्जाता मध्यमव्रीडिता एषा मध्या स्वीया नायिका इति उच्यते पुनः मध्यायामपि पञ्चभेदाः विचित्रसुरता प्ररूढस्मरा प्ररूढयौवना ईषत्प्रगल्भवचना मध्यमव्रीडिता इति एवं पञ्चभेदाः अस्याः भवन्ति तत्र विचित्रसुरतायाः उदाहरणम् एवमस्ति कान्ते तथा कथमपि प्रथितं मृगाक्ष्या चातुर्यमुद्धतमनोभवया रतेषु तत्पूजितान्यनुवदद्भिः अनेकवारं शिष्यायितं ग्रहकपोतशतैर्यथा स्याः तत्र उद्धतमनोभवया उद्धतः नाम अतिशयितः मनोभव नाम कामः यस्याः सा उद्धतमनोभवा तया मृगाक्ष्याः हरिणलोचनायाः रतेषु सुरतक्रीडासु कान्ते तथा कथमपि नाम दयितेन तेन प्रकारेण नाम केनापि प्रकारेण चातुर्यं नाम भणितेः नैपुण्यं वचनस्य नैपुण्यं प्रथितं प्रकटितं तत् पूजितानि तस्याः मृगाक्ष्याः पूजितानि नाम भणितानि अनेकवारं बहुवारम् अनुवदद्भिः अनुकुर्वद्भिः ग्रहकपोतशतैः भवने पालिताः पारावताः ये सन्ति तैः अनेकैः अस्याः नाम मृगाक्ष्याः यथा शिष्यायितं शिष्यवदाचरितं यथा गुरुणा यदुच्यते तत् शिष्याः अनुवर्तन्ते अनुवदन्ति तथैव अत्रापि अनया उक्तं यदस्ति पारावताः तत् अनुवदन्ति स्म इत्यर्थः
अत्र तादृश विचित्र पूजितकरणात् एव अस्याः विचित्र सुरतात्वं संगच्छते। प्ररूढ स्मरा यथा अत्रैव उदाहरणे नाम कांते यथा इत्यादि पद्यं यदस्ति तत्र भवति। तत्रोक्ता नायिका प्ररूढ स्मरा संभवति। तत्र उद्भूत मनोभवा इत्यनेन मुग्धापेक्षया अतिरेकेण स्मरोत्पत्ति वर्णनात् तत् संगच्छते। एवञ्च अत्र सुरत विचित्र सुरत प्ररूढ स्मरयोः सांकर्यं वर्तते। द्वयमपि अस्ति, द्वयोरपि लक्षणानि अत्र अन्वियन्ति। अत्रापि क्वचित् अन्योन्य सांकर्यं आसां लक्ष्येषु दृश्यत एव। पुनः प्ररोढ यौवनाम् उदाहरति। नेत्रे खञ्जन गञ्जने सरसिज प्रत्यर्थि पाणिद्वयं वक्षोजौ करिकुम्भ विभ्रमकरी मत्युन्नतिं गच्छतः कान्तिः काञ्चन चम्पक प्रतिनिधिर्वाणी सुधास्यन्दिनी स्मेरेन्दीवर दाम सोदर वपुः तस्याः कटाक्षच्छटा। प्ररूढ यौवना नाम उद्भूततारुण्या यथा एवं तस्यैव ग्रन्थे वर्तते इयम् इदं पद्यम्। तस्याः नाम सुन्दर्याः नेत्रे खञ्जन गञ्जने खञ्जरीट पराभवकारिणी पाणिद्वयं करतरद्वयं सरसिज प्रत्यर्थी कमल प्रतिस्पर्धी वक्षोजौ करिकुम्भ विभ्रमकरीं स्तनौ हस्ति मस्तक विलासकारिणी अत्युन्नति नाम अत्युच्चतां गच्छतः प्राप्नुतः इत्यर्थः। कांतिः छविः कांचन चंपक प्रतिनिधि सुवर्ण चंपक तुल्यं वाणी वाक् सुधास्यन्दिनी अमृतवर्षिणी वाक् कटाक्षच्छट अपांग दर्शन शोभा स्मेरेन्दीवर दाम सोदर वपुः। स्मेरं नाम प्रफुल्लं भवति, यत् इन्दीवरं कमलं, तस्य दाम नाम माला रज्जुः, तस्याः सोदरं नाम समानमित्यर्थः, वपुः यस्याः सा। अत्र प्रथमावतीर्ण यौवनापेक्षया अस्याः स्तनोन्नतिप्रभृति अतिरेकात् प्ररूढ यौवनात्वम् इत्येतत् सङ्गच्छते। किन्तु सुरतवैचित्र्या अभाने तु प्ररूढस्मरायाः असङ्कीर्णभेदस्य उदाहरणमपि एकं दर्शितम् अनेन। निद्रा निवृत्ता उदिते द्युरत्ने सखीजने द्वारपदं प्रयाते श्लथीकृताश्लेषरसे भुजङ्गे चचालनालिङ्गनतोङ्गनासा इत्यादि। एतत्तु मम्मटाचार्येण विशेषोक्तेः उदाहरणत्वेन इदं पद्यं दत्तमस्ति। अत्र भुजङ्गे इति कामुके इति अर्थः। एवं नाम अनेन प्रकारेण अन्ययोः नाम ईषत् प्रगल्भवचना मध्यमव्रीडितयोः अपि उदाहरणानि अस्माभिः काव्ये द्रष्टव्यानि। तत्र ईषत् प्रगल्भवचनायाः एतदुदाहरणं भवितुमर्हति। सुभग कुरवकस्त्वं किं ममालिङ्गनोत्कः किमु मुखमदिरेच्छुः केसरो नो हृदिस्थः त्वयि नियतमशोके युज्यते पादघातः पादघातप्रियमिति परिहासात् पेशरं काचिदूचे। तथैव मध्यमव्रीडितायाः किञ्चिदाकुञ्चयत्यास्यं मन्दहासाति सुन्दरं दरमुद्रितनेत्रान्ता चुम्बतीशे नितम्बिनी इति इत्येतद् उदाहरणं भवितुमर्हति। अग्रे प्रगल्भनायिकायाः वर्णनम् एवं कृतमस्ति। स्मरान्धा गाढतारुण्या समस्तरतकोविदा भावोन्नता दरक्रीडा प्रगल्भाक्रान्तनायका। स्मरान्धा गाढतारुण्या समस्तरतकोविदा भावोन्नता दरव्रीडा आक्रान्तनायका प्रगल्भा इत्युच्यते। स्मरान्धा नाम स्मरेण कामावेगेन अन्धा नाम विचारहीना भवति। नाम स्थान अस्थान समय असमय इत्यादि विचारयितुं सा न समर्था।
गाढ़तारुण्य गाढ़म नाम अत्युन्नत चरम तारुण्यम यौवनम यस्याः सा गाढ़तारुण्या भवति समग्रावतीर्ण यौवना इत्यर्थ समस्त रतकोविदा समग्र सुरतेषु एषा पंडिता भवति सर्वं जानाति इत्यर्थ भावोन्नता भ्रूभंगादि अनुभावेन प्रकर्षं लब्धवती दरव्रीडा नाम अधिक लज्जाहीना लज्जा तो भवति किंतु आधिक्येन न भवति दरम इत्युक्ते स्वल्पम् इत्यर्थः आक्रांतनायका रमणाय आबद्ध वल्लभा प्रगल्भा नायिका भवति एवं प्रगल्भायाः षड्भेदाः भवन्ति स्मरांधा गाढ़तारुण्या समस्तरतकोविदा भावोन्नता दरव्रीडा आक्रांतनायका चेति षट्भेदाः अत्र दर्शिताः सन्ति तत्र प्रत्येकमपि उदाहरणं दर्शयति तानि उदाहरणानि वयं अग्रिमभागे पश्यामः धन्यवादाः सर्वेभ्यः।